अभिवादये अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ता प्रसारणे। तावत् आदौ प्रमुखाः वार्ताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः भुवनेश्वरनगरे एकं नवं न्यायालयपरिसरम् उद्घाटयेत्। भुवनेश्वरनगरे एव असौ ओडिशा कृषिप्रौद्योगिकी विश्वविद्यालयस्य 40तमे दीक्षान्तसमारोहे अपि उपस्थिता भवेत्। महाराष्ट्रं तावत् अद्य नवं मुख्यमन्त्रिणं प्राप्नुयात्। प्रधानमन्त्रिणः नरेन्द्रमोदिनः उपस्थितौ देवेन्द्र फडणवीसः मुख्यमन्त्रित्वेन पदगोपनीयतार्थं शपथं गृह्णीयात्। संसदः द्वयोः सदनयोः अद्य अनेकानि महत्त्वपूर्णानि विधायिकार्याणि सम्पाद्यन्ते। तावत् लोकसभायां ऐषमः रेल संशोधन विधेयकम् अथ राज्यसभायां भारतीय वायुयान विधेयकम् अवलम्ब्य भवेत् चर्चा। भारतेन पञ्चमं वारं विजिता पुरुष कनिष्ठवर्गीयायाः हॉकी क्रीडायाः एशिया चषक प्रतियोगिता। रोमाञ्चके द्वन्द्वे ह्यः 5-3 इति अङ्कानाम् अन्तरालेन पाकिस्तानदलं पराभूय भारतेन रचितः इतिहासः। साम्प्रतं वार्ताः विस्तृतीकृताः। राष्ट्रपतिपदासीना द्रौपदी मुर्मुः 5 दिवसीयां यात्राम् उद्दिश्य ओडिसा राज्यं गता अस्ति। निजयात्रावधौ राष्ट्रपतिः अनेकेषु महत्त्वपूर्णेषु कार्यक्रमेषु सम्मिलिता भवति। तावत् स्वीययात्रायाः तृतीये दिने अद्य राष्ट्रपतिपदासीना द्रौपदी मुर्मुः भुवनेश्वरनगरे स्थितस्य ओडिशा कृषिप्रौद्योगिकी विश्वविद्यालयस्य 40तमे दीक्षान्तसमारोहे सम्मिलिता भवेत्। सममेव असौ भुवनेश्वरनगरे एकं नवं न्यायालयपरिसरमपि समुद्घाटयेत्। महाराष्ट्र विधानसभा निर्वाचनात् 11 दिवसाभ्यन्तरे महायुतिपक्षतः देवेन्द्र फडणवीसः मुख्यमन्त्री निर्वाचितं गतः। एकनाथ शिन्देः अथ अजित पवारः च उपमुख्यमन्त्रित्वेन चितौ जातौ। महाराष्ट्रे महायुतेः एते त्रयः नेतारः राजभवनं गत्वा राज्यपालं च सम्मिल्य महायुतिप्रशासनसङ्घटनस्य प्रस्तावं समुपस्थापितवन्तः। तावत् अद्य सायं 5:30 मुम्बईनगरस्य ऐतिहासिके आजाद मैदानस्थले शपथग्रहणसमारोहः समायोजितः भवेत्, यत्र प्रधानमन्त्री नरेन्द्र मोदी मुख्यातिथिरूपेण उपस्थितः भवेत्। ज्ञातव्यमस्ति यत् देवेन्द्र फडणवीसः महाराष्ट्रस्य नवमुख्यमन्त्रित्वेन शपथं ग्रहीतुं सर्वथा सन्नद्धः। एतदपि ध्यातव्यं यत् फडणवीसः विधायिदलस्य नाम भाजपा एतेतस्य अपि नेतृत्वेन निर्वाचितः जातः। संसदः सदनद्वये अद्य अनेकानि महत्त्वपूर्णानि विधेयकानि उद्दिश्य चर्चासत्रम् आयोज्येत। अथ कानिचन विधेयकानि अद्यैव अभ्युपगतानि अपि भवेयुः इति समाकल्यते। तावत् लोकसभायाम् अद्य ऐषमः रेल संशोधन विधेयकम् आधृत्य चर्चाक्रमः प्रवर्धितः भवेत्। एतदतिरिच्य गृहमन्त्री अमित शाहः ऐषमः आपदा प्रबन्धन संशोधन विधेयकम् आश्रित्य लोकसभायां चर्चां समारभेत। अथ राज्यसभायाम् अद्य ऐषमः भारतीय वायुयान विधेयकम् आलक्ष्य अपि चर्चा जायेत। एतत् सर्वं समेत्य एव सदनद्वये प्रश्नकालावधौ विभिन्नमन्त्रालयाः प्रश्नान् अपि उत्तरेयुः। भूटानदेशस्य नरेशः जिग्मे खेसर नामग्याल वांगचुक इत्येषः द्विदिनात्मिकीं यात्रामुद्दिश्य अद्य भारतं समायाति। अत्रान्तरे असौ प्रधानमन्त्रिणा मोदिना समं द्विपक्षीयाः वार्ताः कुर्यात्। सममेव विदेशमन्त्रिणं डॉक्टर एस जयशङ्करमपि भूटाननरेशः सम्मिलेत्। यात्रायाः उद्देश्यं द्वयोः देशयोः मध्ये सम्बन्धानां सुदृढीकरणमस्ति इति अवधातव्यम्।
सम्भलहिंसायाः अनन्तरं राजनीतिपराणि प्रकरणानि न भवन्ति पिहितानि। राजनीतिकदलानि एतस्मिन् विषये निरन्तरं निरर्गलं वक्तव्यं सम्प्रकाश्य स्वराजनीतिं द्योतयन्ति इति प्रतिभाति। ह्यः सम्भलजनपदप्रशासनपक्षतः राहुलगान्धिं समालक्ष्य प्रकाशिते अपि निर्देशे कांग्रेसदलीयः नेता राहुलगान्धिः अथ कांग्रेसदलीया नेत्री प्रियंका गान्धी च सम्भलजनपदं गन्तुं सिद्धौ दृष्टिं गतौ, परन्तु गाजीपुरसीमाक्षेत्रे आरक्षिबलैः तयोः रोधः जातः। एषः रोधः प्रायः सार्धैकहोरावधये जातः। तदनन्तरं प्रियंका राहुलौ दिल्लीं प्रति प्रत्यावर्तितौ। तावदत्र प्रश्नः उद्भवति यत् प्रियंका राहुलौ यावत्कालं तदा सीमक्षेत्रे आस्तां तावत् परिवहनव्यवस्था अत्यन्तसम्मर्दमयी अपि दृष्टिं गता इति। भारतीय जनता पार्टी इत्येतस्य दलस्य राष्ट्रीयः प्रवक्ता सुधांशु त्रिवेदी तावत् एतस्मिन् विषये वार्ताहराणां समक्षं न्यरूपयत् यत् राहुलगान्धेः सम्भलजनपदं यावत् प्राप्तुं यः अनधिकृतः प्रयासः कृतः वस्तुतः तत्पृष्ठे स्वराजनीतिसंवर्धनमेव इति। राहुल गांधी जी संवेदनशील इस समय जो क्षेत्र है वहां संभल में जाने का प्रयास करते नजर आए। समाजवादी पार्टी के वरिष्ठ नेता प्रोफेसर राम गोपाल यादव जी ने यह कहा है कि कांग्रेस औपचारिकता निभा रही है। मैं उनके बयान में को थोड़ा अलग रूप में कहना चाहूंगा कि कांग्रेस औपचारिकता नहीं विवक्षता निभा रही है। ऐसा प्रतीत होता है कि सिर्फ मीडिया आकर्षण पाने के लिए उन्होंने इंडी गठबंधन को साथ न रख पाने की छटपटाहट में यह कार्य किया है। और यहां पर दोनों पार्टियों के बीच में देखिए कितना बेहतरीन बंद चल रहा है। विदेशमन्त्री डॉक्टर एस जयशंकरः गतदिने राज्यसभायां भारत-चीन-सम्बन्धविषये अथ LAC इति नियन्त्रणरेखास्थितिविषये अपि वक्तव्यं प्रकाशितवान्। असौ उक्तवान् यत् 20-20-तमे वर्षे भारतसीमायां चीनदेशीयसैनिकानाम् अवैधप्रवेशकारणात् सीमवर्तिषु क्षेत्रेषु शान्तिसौहार्दभावः भग्नः सञ्जातः आसीत्। अस्माकं सम्बन्धाः च असामान्याः सञ्जाताः आसन्, परम् अस्माभिः निरन्तरं कृतैः कूटनीतिकप्रयासैः सम्बन्धेषु परिष्कारः समायातः। असौ उक्तवान् यत् अधुना पूर्ववर्ती लद्दाख क्षेत्रात् चरणबद्धरीत्या पूर्णरूपेण सैनिकानां प्रत्यावर्तनं सञ्जातम् इति। Situation arising after our counter deployment called for a multiple set of responses. The immediate priority was to ensure disengagement from friction points so that there would be no further untoward incidents or clashes. This has been fully achieved, as I will explain. The next priority will be to consider de-escalation that would address the massing of troops along the LAC with associated accompaniments. It is also evident that the management of border areas will require further attention in the light of our recent experiences. तावत् विदेशमन्त्री डॉक्टर एस जयशंकरः राज्यसभायाम् इतोपि कथितवान् यत् सम्बन्धैः सममेव शान्तिस्थापना अपि आवश्यकी अस्ति। एतदर्थमसौ रक्षामन्त्रिणः अथ चीनदेशस्य स्वीयसमकक्षेण समं सम्पर्कं साधयति। तत्र स्थितेः परिष्कारार्थं द्वयोः देशयोः अधिकारिणः सततं संवादं समाचरन्ति। विदेशमन्त्री डॉक्टर एस जयशंकरः अथ कुवैतदेशस्य विदेशमन्त्री अब्दुल्ला अली अल याहिया इत्येषः गतदिने दिल्ल्याम् एकं प्रतिनिधिमण्डलस्तरीयम् उपवेशनं समाचरितवन्तौ। अत्रान्तरे विदेशमन्त्री जयशंकरः मध्यपूर्ववर्तीक्षेत्रस्य अथ पश्चिमेशिया क्षेत्रस्य प्रवर्तमानस्थितिविषये चिन्तां प्रकटितवान्। अथ उक्तवान् यत् एतस्यां स्थित्यां भारत-कुवैतदेशाभ्यां परस्परं सुदृढः सम्पर्कः साधनीयः इति। तत्रैव कुवैतदेशस्य विदेशमन्त्री अब्दुल्ला अली अल याहिया इत्येषः प्रधानमन्त्रिणः नरेन्द्रमोदिनः प्रयासान् प्रशंसितवान् अथ उक्तवान् यत् प्रधानमन्त्री नरेन्द्रमोदी जगतः सर्वाधिकेषु बुद्धिमत्सु जनेषु अन्यतमः इति। असौ उक्तवान् यत् प्रधानमन्त्रिणः प्रयासैः भारतं वैश्विकमञ्चे नवं कीर्तिमानम् अर्जयति। कुवैतदेशस्य विदेशमन्त्री सबलम् उक्तवान् यत् भारत-कुवैतदेशौ सम्मिल्य कार्यं समाचरिष्यतः।
उत्तरप्रदेशस्य मुख्यमंत्री योगी आदित्यनाथः गतदिने लखनऊनगरे विधिव्यवस्थायाः स्थितिमालक्ष्य अधिकारिभिः समं समुपवेशनं समाचरितवान्। उत्तरप्रदेशे विधिव्यवस्थायाः समीक्षां च असौ बृहद्रीत्या विहितवान्। दृश्यश्रव्यतन्त्रमाध्यमेन आयोजिते अत्र उपवेशने उत्तरप्रदेशस्य सर्वे अपि आरक्षिप्रमुखाः वरिष्ठाधिकारिणः च सम्मिलिताः अभवन्। भारतेन 29 वर्षवयोमितायाः पुरुषवर्गीय क्रिकेट् क्रीडायाः एशिया कप इत्याख्यप्रतियोगितायाः उपान्त्यचक्रे स्थानं सुनिश्चितमस्ति। ह्यः क्रीडितं गते द्वन्द्वे भारतीयदलेन UAE इत्येतद्दलं 10 पुरस्सरं पराजितम्। श्वः तावत् प्रतियोगितायाः एतस्याः उपान्त्यचक्रे श्रीलङ्कादलविरुद्धं सङ्घट्टः भारतस्य भवेत्। अफगानिस्तानदेशे एड्स् इति रोगस्य 209 प्रकरणानि पुष्टिं गतानि। तत्रत्येन स्वास्थ्यमन्त्रालयेन सूचितं यत् अफगानिस्ताने एड्स् इति रोगस्य उपचारार्थं 8 केन्द्राणि अथ 61 परीक्षणकेन्द्राणि सक्रियाणि सन्ति। तत्र हि सम्पूर्णे अपि देशे पीडितेभ्यः आवश्यकाः स्वास्थ्यसेवाः प्रदीयमानाः सन्ति। भारतेन पञ्चमं वारं पुरुषकनिष्ठवर्गीयायाः हॉकी क्रीडायाः एशिया चषक प्रतियोगिता विजिता। तावत् गतदिने क्रीडिते रोमाञ्चके द्वन्द्वे 5-3 इत्यङ्कानाम् अन्तरालेन पाकिस्तानदलं पराभूय भारतेन अनुक्रमं तृतीयवारं प्रतियोगिता एषा विजिता अस्ति। तावत् सिङ्गापुरदेशे आयोज्यमानायाः विश्वशत्रुञ्जयप्रतियोगितायाः 8मे क्रमे ह्यः भारतस्य डी गुकेशः अथ चीनदेशस्य डिङ्ग् लिरेन् इत्यसौ च सम्मुखौ जातौ, यत्र पुनरपि द्वयोः मध्ये स्पर्धा समत्वे समाप्तिं गता। 14-क्रमसमन्वितायाः प्रतियोगितायाः एतस्याः 9मः क्रमः शुक्रवासरे अर्थात् श्वः भवेत्। वस्तुतः विश्वशत्रुञ्जयप्रतियोगितायाम् एतस्यां साम्प्रतं द्वयोः क्रीडकयोः मध्ये यः अपि सार्धसप्ताङ्कान् समर्जयेत् असौ एव अन्ततः विजेतृत्वं भजेत इति अवधेयास्पदम्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।